नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चंपूकाव्यस्य पंचमभागस्य विषये आलोचनां कुर्मः। एतस्य पंचमभागस्य विषयस्य नाम भवति यशस्तिलकचंपूः सोमदेवाः। तर्हि अयान्तु विषयारम्भं कुर्मः। यशस्तिलकचंपूः एकं चंपूकाव्यं भवति। यशस्तिलकचंपूकाव्यस्य रचयिता सोमदेवः अस्ति। सोमदेवस्य गुरोः नाम नेमिदेवः आसीत्। नेमिदेवस्य सोमदेवः शिष्याः भवति। यशस्तिलकचंपूकाव्ये अष्टौ उच्छ्वासाः सन्ति। सोमदेवः तृतीय कृष्णदेवस्य सभापण्डितः आसीत्। तृतीय कृष्णदेवः राष्ट्रकूटवंशे जनीम् अलभत। यशस्तिलकचंपूग्रन्थस्य प्रणयनकालः 1016 विक्रमाब्दमभितः भवति। इदानीं कश्चन प्रश्नः जायते, कस्मात् यशस्तिलकचंपूग्रन्थस्य प्रणयनकालः 1016 विक्रमाब्दमभितः भवति। तत्र उच्यते तृतीय कृष्णदेवस्य शासनकालः 1016 विक्रमाब्दम् अभितः भवति इति कारणात् यशस्तिलकचंपूग्रन्थे मुख्यरूपेण सुदत्तमुनेः उपदेशेन जैनमतावलम्बनं यशोधरराजस्य विषयः वर्णितः अस्ति। यशोधरराजं सुदत्तमुनिः उपदिष्टवान्। यशोधरराजः जैनधर्मम् अवलम्बितवान्। यशस्तिलकचंपूग्रन्थे गद्यकाव्यसदृशी कथान्तरे कथा कथिता अस्ति। यथा कादम्बरी गद्यकाव्ये बाणभट्टः कथान्तरे कथां कथितवान् अस्ति। यशस्तिलकचंपूग्रन्थे सोमदेवः प्रारम्भिकपद्येषु एतान् कविपुङ्गवान् एव स्मरणम् अकरोत्। ते च कविपुङ्गवाः इत्थं भवन्ति, यथा भारवीः, भवभूतिः, भर्तृहरिः अथवा भट्टिः, मेण्ठाः अथवा भर्तृमेण्ठाः, गुणाढ्याः, भाषाः, कालिदासाः, बाणभट्टाः, मयूराः, नारायणाः, माघाः, राजशेखराः इत्यादीन् स सोमदेवः यशस्तिलकचंपूग्रन्थे स्मरणम् अकरोत्। यशस्तिलकचंपूग्रन्थस्य अन्य नाम भवति यशोधर्मराजचरितम्। सोमदेवस्य अन्य नाम भवति सोमप्रभसूरी।
यशस्तिलकचम्पुकाव्ये प्रधानः रसः वीररसः भवति। वीररसस्य स्थायीभावः उत्साहः भवति। यशस्तिलकचम्पुकाव्ये नायकः यशोधरः अस्ति। यशोधरस्य नायकस्य वीरत्वस्वभावः यशस्तिलकचम्पुकाव्ये वर्णितः अस्ति। यशस्तिलकचम्पुकाव्ये मुख्या रीति गौड़ी भवति। यशस्तिलकचम्पुकाव्ये मुख्या वृत्तिः कैशिकी भवति। यशस्तिलकचम्पुकाव्यस्य नायिका तिलका अस्ति। अद्य एतावत् पर्यन्तं चम्पुकाव्यस्य पञ्चमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः षष्ठभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।